ॐ नमो वेङ्कटेशाय श्रीवेङ्कटेशपदपङ्कजधूलिपङ्क्तिः तरणी नवीना सर्वागपुञ्जहरणाय च धूमकेतुः पायादनस्य शरणं स्वयमेव लोकम् शेषादृगेह तव कीर्तितरङ्गपुञ्जा आ पुनानः मत्कर्णयुग्मविपरे परिगम्य सम्य कलु तापभङ्गम् वैकुण्ठराजसकलोऽपि दनेशवर्गो नीतोपमानसरणिं त्वयि विश्वसित्रा तस्मादयं स समयः परीहासवाचाम् इष्टं प्रपूर्य कुरु मां कृतकृत्यसङ्गम् श्रीमन्नरास्तु कतिचिद्धनिकांश्च केचित् क्षोणीपतीं कतिचिदत्र च राजलोकान् आराधयन्तु मलशून्यमहं तं कल्याणलाभजननाय समर्दमेकम् लक्ष्मीपतित्वमखिलेश तव प्रसिद्धमत्रप्रसिद्धमवनौ मध किंचन त्वं तस्योपयोगकरणाय मया त्वया च कार्यः समागमैदं मनसि स्थितं मे शेषाद्रिनाथ भवतायमहं सनातः सत्यं पदामि भगवन्स्वमनातये तस्मत्कुरुष्व मददीप्सितकृत्यजाला मे वत्वदीप्सितकृतौ तु भवन् समर्दः क्रुद्धो यदा भवसि तत्कर्षणमेव भूपो रङ्कायते त्वमसि चेत्कलु तोषयुक्तः भूपायते तनिखिला श्रुतिवेद्यरङ्का इच्छाम्यतस्तवधया जलवृष्टिपातम् अङ्गीकृतं सुविरुधं भगवं स्वयेति मद्भक्तपोषणमहं सततं करोमि आविष्कुरुष्वमयि तत्सततं प्रदीने चिन्ताप्रहरमयमेव हि योग्यकालः सर्वासुजातिषु मया सर्वासु तु समत् त्वमेवा निष्बीयते तव विभो करुणा प्रवाहत् प्रह्लादपाण्डुसुतबल्लवगृद्रुकादौ नीचो न भाति मम कोप्यत एव हेतोः सम्भावितास्तु परिभूतिमतप्रयान्ति दूर्ताजपं हि कपटैकपरा जगत्या प्राप्ते तु स्याद्वै परित्यमिव कौरवपाण्डवानाम् श्रीवेङ्कटेश तव पादसरोजयुग्मे संसारदुःखशमनाय समर्पयामि बास्वत्सदष्टकमिदं रचितं प्रभाकरोह मनिशं विनयेन युक्तः श्रीशालिवाहनशकेशर संख्यामितेत विजयाभिधपत्सरेयं श्रीकेशवात्मजैदं यतनोत्समल्पम् स्तोत्रं प्रभाकर इति प्रदीताभिधाना इति गार्ग्यकुलोत्पन्न इषोदगर्भजकेशात्मजप्रभाकरकृतिषु श्रीवेङ्कटेशाष्टकस्तोत्रं समाप्तम् श्रीकृष्णदासतनुजस्य मया तु गङ्गा विष्णोरकारि किल सूचनयाष्टकं यत्